ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रेयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे नमः संस्कृताय। श्रूयते? आं महोदय श्रूयते। कथं सन्ति भवत्यः? सम्यक् अस्मि महोदय। भवान् कथम् अस्ति? सम्यक् अस्ति भवती। शब्दः श्रूयते? महोदय शब्दः श्रूयते खलु? श्रूयते। क्लेशः न अनुभूयते वा? न अनुभूयते क्लेशः। अस्तु, सम्यक्। दीपान्विता भगिनी भवती कथमस्ति? सम्यक् अस्मि। सम्यक् अस्ति भवती। पूर्वस्मिन् वर्गे आसीत् भवती? न महोदय। नासीत् महोदय। भवत्याः एव परीक्षा आसीत् खलु? आं महोदय। अंकिता भगिनी भवती कथमस्ति? सम्यक् अस्मि महोदय। शोभनम्। पठनं चलति किञ्चित्? अद्य कतमः वर्गः? हरि ओम्। दशमः वर्गः। अद्य दशमः वर्गः। इतोपि कति वर्गाः अवशिष्टाः? द्वौ वर्गौ अवशिष्टौ। शोभनम्। वर्गं कृत्वा कोऽपि लाभः अभवत्? आं महोदय, बहु लाभः भवति। बहवः लाभाः अभवन्। आं महोदय। दीपान्विता भवती परीक्षायाः कारणात् अनेकं वर्गं न कृतवती खलु? आं महोदय।
दृश्यते? हरि ओम। आम दृश्यते। दृश्यते खलु? अत्र काश्चन विभक्तयः अस्माभिः साधिताः आसन् खलु? पञ्चमी विभक्ति पर्यन्तं वयं साधितवन्तः। अत्र स्पष्टं दृश्यते उत अस्पष्टम् अस्ति? स्पष्टं दृश्यते। स्पष्टं दृश्यते खलु? क्लेशः नास्ति खलु? तर्हि वयं नास्ति क्लेशः। पञ्चमी विभक्तिं यावत् पठितवन्तः। अद्य षष्ठीविभक्तेः पश्यामः। अत्र इतः कुर्वन्तु भवत्यः अनुवाद कुर्वन् इत्यतः अनुवादं कुर्वन्तु। प्रथमं वाक्यं किमस्ति? पठतु। বোম্বাগড়ে রাজা গঙ্গার ঘাটে দরিদ্রদের 2 হাতে ঐশ্বর্য দান করছেন। वाक्यं वदन्तु सर्वे। বোম্বাগড়स्य রাজা গঙ্गायाः घाटे किं भविष्यति? तीरे। गंगायाः तीरे। गंगायाः तीरे दरिद्रान् हस्ताभ्यां ऐश्वर्यं ददाति यच्छति वा? ददाति यच्छति वा? वाक्यं साधु अस्ति वा? दरिद्रेभ्यः। अत्र करोतु बोम्बागडस्य इति न कृत्वा बोम्बागडजनपदस्य इति कुर्वन्तु। बोम्बागडजनपदस्य राजा गंगायाः तीरे अथवा गंगातीरे साकल्येन लिखन्तु। साकल्येन कथार अर्थ হচ্ছে একসঙ্গে। तर्हि किं कुर्वन्ति? बोम्बागडजनपदस्य राजा गंगायाः तटे अथवा गंगातीरे दरिद्रेभ्यः हस्ताभ्याम् ऐश्वर्यं ददाति। अनन्तरं किं वाक्यमस्ति? শিক্ষকেরা তোমার বাবার ফোন নাম্বার তোমার থেকে চাইছেন। वाक्यं वदन्तु। शिक्षकाः तव पितुः दूरवाण्याः সংখ্যান নাম্বার কি হবে? तव पितुः दूरवाणी संख्या इति शब्दः अस्ति। तर्हि किं भविष्यति? তাহলে সংখ্যা লত শব্দের মতো হবে দূরবাণী সংখ্যা তোমার থেকে। তসমাৎ তোমার থেকে তসমাৎ তব না মহোদয়, এক মিনিট। न महोदय, एक मिनिट। अस्य संस्कृतं किं भविष्यति? What? What হবে?
तिष्ठतु महोदय क्षणं क्षणं तिष्ठतु महोदय तिष्ठतु महोदय क्षणम् अवगतवती महोदय तत् हो गई अत्र भविष्यति उच्चारणं किं भविष्यति वत् त्वत् ते तत् कथं वदति भवती वत् हम्म चाइछेन हम्म इच्छा हम्म इच्छति इच्छन्ति याचन्ते इच्छन्ति शिक्षकाः तव पितुः दूरवाणी संख्याः त्वत् इच्छन्ति शिक्षकाः तव पितुः दूरवाणीसङ्ख्याः त्वत् इच्छन्ति अथवा याचन्ते अन्ये अन्ये वदन्तु भोः তোমরা আমাদের বাড়ির থেকে মাটি রাস্তা দিয়ে মজার জন্য শুভঙ্করের বাড়ি যাচ্ছ সুপর্ণাম বিহায় अन्याः वदन्तु चेष्टन्ताम् यूयम् अस्माकं गृहात् पथेन अस्तु आनन्दाय शुभङ्करस्य गृहं गच्छथ यूयम् अस्माकं गृहात् मृत्मार्गेण मोदाय शुभङ्करस्य गृहं गच्छथ एवं लिखन्तु अस्तु यूयम् अस्माकं गृहात् मृत्मार्गेण मोदाय शुभङ्करस्य गृहं गच्छथ जयश्रीं सुपर्णाञ्च विहाय अन्ये बालिका दुटी पेन दिए प्रकृतिर छवि आँकছে बालिका दुटी पेन दिए प्रकृतिर छवि आँकছে चेष्टन्ताम दीपान्विता बालिके कलमाभ्यां प्रकृत्या चित्रं अंकितवन्तौ बालिका दुटी अंकितवन्तौ भविष्यति उत अंकितवत्यौ भविष्यति अंकितवत्यौ आम् अंकितवत्यौ अंकितवती अंकितवत्यौ अंकितवत्या बालिके लेखनीभ्यां प्रकृत्याः चित्रम् अंकितवत्यौ आक्षे तर्हि अंकतः इति करोतु आक्षे अंकतः अंकति अंकतः अंकन्ति अंकतः वा अंकनं कुरुतः न भवति तर्हि प्रकृत्याः चित्रम् चित्रस्य अंकनं कुरुतः इति कुरुतः चित्रम् अंकतः इति आसीत् तस्य स्थाने चित्रस्य अंकनं कुरुतः इति भविष्यति चित्रं चित्रस्य भविष्यति चित्रं
अंकितवत्यौ चित्रस्य अंकनं कुरुतः। आम्। इदानीं दीपान्विता अथवा अंकिता उभयोः मध्ये या कापि वक्तुमर्हति। अन्येन শিশুরা খেলার জন্য মায়ের কোল থেকে নামছে। शिशवः হুম क्रीडनाय হুম मातुः হুম क्रोडात् মাধো ক্রোড়াৎ হুম नाम च इत्युक्ते किं भविष्यति? जानन्ति वा कोऽपि? न भवति। अधोनामति वा? हम्म। किं भविष्यति? वदतु वदतु। अधोनामति अवतरति। शिशुरा इति तर्हि अवतरन्ति। अवगतवती? महोदय तर्हि शिशवः क्रीडनाय मातुः क्रोडात् अथवा मातुः अंकः नाम क्रोडः मातुः अंकात् अवतरन्ति। भूल संशोधन करो। कुत्र प्रमादः अस्ति तस्य संशोधनं कर्तव्यम् अस्ति। वाक्यं किमस्ति? रामस्य भ्रातरः नदीत् गृहं गच्छति। नदीतः गृहं गच्छन्ति। रामस्य भ्रातरः नदीतः गृहं गच्छन्ति। गच्छति उत गच्छन्ति? गच्छन्ति भ्रातरः नदीतः भ्रातरः गृहं गच्छन्ति। गच्छन्ति। सर्वे वदन्तु। तूष्णीं मा तिष्ठन्तु। मुखोद्घाटनं कुर्वन्तु। अंकिता भगिनी भवती अपि वदतु। वयं भ्रमणाय अस्माकं एषः वर्गः अस्ति सम्भाषणवर्गः। सम्भाषणवर्गे सर्वैः सम्भाषणं कर्तव्यम् अस्ति। अतः भवत्यः यदि तूष्णीं तिष्ठन्ति तर्हि सम्भाषणं न भविष्यन्ति खलु। अतः सम्भाषणाय सर्वैः अतूष्णीं भाव्यम्। तर्हि वदन्तु। वयं भ्रमणाय कलिकातात् नदीमार्गेण हुगली गच्छामः। वयं भ्रमणाय कलिकातातः नदीमार्गेण हुगलीं गच्छामः। हुगलीं गच्छामः अथवा हुगली नगरीं गच्छामः। राम वनात् सुग्रीवस्य पत्न्याः भ्रातुः गृहं गच्छति। रामः वनात् रामः सुग्रीवस्य पत्न्याः सुग्रीवस्य पत्न्याः भ्रातुः गृहं गच्छति। राम शब्देन सह विसर्ग भवति। एतद् विहाय कोऽपि प्रमादं न अन्वेषणामि। सर्वं शोभनमेव अस्ति। आम् মহোদয়, খুঁজে পাচ্ছি না বা খোঁজার চেষ্টা করছি, খুঁজে পাচ্ছি না। নৈব প্রাপ্নোমি, খুঁজে পাচ্ছি না। নৈব প্রাপ্নোমি অথবা চেষ্টা করছি। চেষ্টাম করোমি,
चेष्ट धातु अस्ति चेष्टते चेष्टेते चेष्टन्ते चेष्टसे चेष्टेते चेष्टध्वे चेष्टे चेष्टावहे चेष्टामहे चेष्ट धातु अस्ति अथवा यतनं करोमि यतनं यतते यतेते यतन्ते संभाषणादिषु अथवा कुत्रचित् संभाषणं भवति चेत् नाम वक्तृत्व भाषणादिकं कुत्रचित् भवति चेत् ये प्रथमम् आगच्छन्ति मञ्चं प्रति आगच्छन्ति ते किं वदन्ति सभायां समुपस्थितेभ्यः सर्वेभ्यः गुरुवर्येभ्यः आचार्येभ्यः मित्रेभ्यश्च यथायोग्यं प्रणामादिकं विनिवेद्य अहं यथाशक्ति इदं विषयं वक्तुं यते আমি সকলকে আমি যথাযোগ্য প্রণামাদি বিনিবেদন করে আমি কিছু আমার এই বিষয়ের যথাসম্ভব চেষ্টা করছি বলার জন্য ইয়াতে ইয়াতে নামা চেষ্টে আমি চেষ্টা করছি ইয়াতাবতী आम् महोदय संस्कृत व्याकरणे रूपं कीदृशं भवति यतते यतेते यतन्ते अस्तु अथवा संस्कृते एकं प्रसिद्धं सूत्रमस्ति ये संस्कृतं पठितवन्तः ते सर्वेपि जानन्ति प्रायः तुल्यस्य प्रयत्नं सवर्णम् अस्ति खलु सूत्रं तुल्यस्य प्रयत्नं सवर्णम् तत्र प्रयत्नं नाम चेष्टा आम् इदानीम् अनन्तरं किम् अस्ति तर्हि सुग्रीवस्य पत्न्याः भ्रातुः सुग्रीवस्य कः श्यालकः इदानीम् अरण्यस्य वानराः वृक्षात् वृक्षेषु व्रजन्ति नगरस्य मार्गात् मार्गेषु अटन्ति अरण्ये बानराः वृक्षात् वृक्षेषु व्रजन्ति एक मिनिट एक मिनिट श्रूयते आम् महोदय श्रूयते आम् वदतु किं किं वदन्ति स्म अरण्ये बानराः वृक्षेभ्यः वृक्षेषु व्रजन्ति
वाक्यं वाक्यं साधु एव अस्ति। आम् अरण्यस्य महोदय। वानराः अथवा अरण्ये वानराः, उभयमपि सम्भवति। तो अरण्यस्य अथवा अरण्ये वानराः नगरस्य मार्गात् वृक्षात् वृक्षेषु व्रजन्ति, नगरात् मार्गात् मार्गेषु अटन्ति, अथवा मार्गात् वृक्षात् वृक्षान्तरं व्रजति, मार्गात् मार्गान्तरम् अटन्ति। इदानीं सप्तमी विभक्तिरस्ति। अनुवादं कुर्वन्तु। রাম মধ্যাহ্নে শ্যামের থালা থেকে ক্ষুধা নিবৃত্তির জন্য হাত দিয়ে ভাত খাচ্ছে। কিম ভবিষ্যতি বাক্যম? रामः मध्याह्ने श्यामस्य स्थालिकायाः क्षुधानिवृत्ताय हस्तैः अन्नं खादति। वाक्यं साधु अस्ति वा? अहं वदामि महोदय। वदतु। रामः मध्याह्ने श्यामस्य स्थालिकात् क्षुधानिवृत्त्यै हस्तेन अन्नं खादति। वाक्यं साधु अस्ति। हस्तेन पूर्ववाक्यं साधु अस्ति। আমি মানে হস্তেন হবে, হস্তই বলেছিলাম। हस्ते न হবে हस्तेই বলেছিলে। হ্যাঁ, इतोपि भवत्या प्रमादः कृतः आसीत्। क्षुधा निवृत्तस्य इति उक्तवती भवती जयश्री भगिनी। क्षुधा निवृत्तिः मति शब्दवत् भविष्यति। मति शब्दस्य चतुर्थ्यां किं भवति? मत्यै मतये भवति खलु? किं भविष्यति? क्षुधा निवृत्त्यै अथवा क्षुधा निवृत्तये खलु? इतोपि सुपर्णा भगिनी एकत्र प्रमादं कृतवती अस्ति। कोऽपि वक्तुम् अर्हति वा? मध्याह्ने इति तु सम्यगेव अस्ति। स्थालिका उक्तवती भवती। स्थालिकायाः हाँ। पूर्वम् एवं चिन्तितवती, परं विस्मृतवती। ते रामः मध्याह्ने श्यामस्य स्थालिकायाः क्षुधानिवृत्तये अथवा क्षुधानिवृत्त्यै हस्तेन किं करोति? अन्नं খাদতি। তোমরা বিকেল বেলা শহর থেকে খেলার জন্য শিক্ষকের গাড়িতে করে বিদ্যালয়ে যাচ্ছ। সুপর্ণাম জয়শ্রীম চ বিহায় अन्याः वदन्तु। यूयम् अपराह्ने नगरात् क्रीडनाय वा क्रीडार्थं शिक्षकस्य यानेन विद्यालयं गच्छतः। विसर्ग न भवति। गच्छथ बहुवचने, मध्यमपुरुष बहुवचनस्य रूपम्। यूयम् अपराह्ने नगरात् क्रीडनाय अथवा क्रीडार्थं शिक्षकस्य यानेन विद्यालयं गच्छत। तीसरः विहाय अन्यः
আমরা দুজন পাঠশালায় অভ্যাসের জন্য শিক্ষকের বই থেকে পেন দিয়ে অক্ষরগুলি লিখছি। সরলমেব अस्ति চেষ্টান্তাম। आवाम হুম হুম पाठशालायां आवां पाठशालायां शिक्षकस्य अभ्यासेर पुस्तकात् जन्य शिक्षकस्य पुस्तकात् कलमेन कलमेन अभ्यासेर जन्य तस्य संस्कृतं किं भविष्यति? अभ्यासेर जन्य तस्य संस्कृतं अभ्यासं करणेन अभ्यासाय भाषाय चर्चाय अभ्यासाय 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 अक्षराणि लिखतः अक्षराणि लिखतः लिखतः আমরা দুজন ইতি अस्ति लिखावः लिखावः हाँ लिखावः हाँ आवां लिखावः आवां पाठशालायाम् अभ्यासाय शिक्षकस्य पुस्तकात् लेखन्या अक्षराणि लिखावः। রামের পুত্র শ্যামের বাড়ির থেকে পড়ার জন্য বাসে করে সকালবেলা স্কুলে যাচ্ছে। বাক্যম वदन् किं महोदय? आम् आम् रामस्य पुत्रः श्यामस्य गृहात् पठनार्थं बासयानेन प्रभाते विद्यालयं गच्छति। प्रभाते प्रातः विद्यालयं गच्छति। रामपुत्रः श्यामस्य गृहात् पठनाय बासयानेन विद्यालयस्य कक्षात् प्रातः विद्यालयं महोदय प्रभाते न भविष्यति वा? प्रभाते इत्यपि भविष्यति, तदपि भविष्यति, एतदपि भविष्यति। अनन्तरं किमस्ति? अपराह्णे रवेः गृहं जयश्री भगिनी म्यूट करोतु। अनन्तरं किमस्ति? लता স্কুলের ক্লাসরুম থেকে খেলার জন্য শ্যামের সাইকেলে করে বিকেলবেলা রবির বাড়ি যাচ্ছে। कश्चित् लता वदति वा? विद्यालयस्य कक्षात् क्रीडनाय श्यामस्य विद्यालयस्य कक्षात् न भवति, कक्षायाः। न श्रूयते महोदय। विद्यालयस्य कक्षायाः विद्यालयस्य कक्षात् कक्षायाः क्रीडनाय श्यामस्य द्विचक्रयानेन द्विचक्रिकायानेन अथवा द्विचक्रिकया अपराह्णे
अपराह्ने রবির বাড়ি যাচ্ছে রবি শব্দः মুনি শব্দবৎ ভবিষ্যতি मुनि शब्दस्य रूपाणि स्मरन्ति वा मुनिः मुनि रवेः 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 कवेः मुनेः रवेः गृहं गच्छति रवेः गृहं गच्छति अनन्तरं तर्हि वाक्यं पूर्णं किं भवति एकवारं पूर्णं वाक्यं वदतु लता विद्यालयस्य कक्षायाः क्रीडनाय श्यामस्य द्विचक्रिकया अपराह्ने रवेः गृहं गच्छति रवेः गृहं गच्छति साधु दीपान्विता भगिनी भवती वदतु কবিরা বিকেল বেলা রবিবাবুর বাড়ির থেকে ট্রেনে করে ভাত খাওয়ার জন্য নিজের বাড়ি যাচ্ছেন कवयः अपराह्ने कवयः अपराह्ने रविमहोदयस्य रविमहोदयस्य गृहात् गृहात् रेलयानेन रेलयानेन अन्नं खादनाय अनन्तरं हरि ओम् अन्य कोऽपि वदतु पूर्णं वाक्यं करोतु कवयः अपराह्ने रविमहोदयस्य वदामि किम्? रविमहोदयस्य गृहात् रेलयानेन अन्नं खादितुं স্বগৃহম এখানে গৃহাণী হবে কবিরা এখানে আছে অনেকগুলো গৃহ আছে নিজের তাদের সামান্য প্রয়োগ হতে পারে অনেক সময় এক বচনে হয় যেমন আমরা অন্নম খাদতি সামান্য প্রয়োগ হয় যেমন আমরা বলি না অন্নম খাদতি অন্ন কি বলতে এক বচনে একটাই অন্ন খায় কেউ না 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 সামান্য প্রয়োগ হ্যাঁ সামান্য প্রয়োগে স্বগৃহম গচ্ছন্তি স্বগৃহম কারণ নিজেদের কাছে একটাই করে তো গৃহ তাদের কাছে নিজের তো অনেক বাড়ি হচ্ছে না তাই না স্বগৃহম এরকম একটা হতে পারে স্বগৃহাণি গচ্ছন্তি হ্যাঁ হ্যাঁ स्वस्वगृहम् आत्मनः गृहम् स्वस्य गृहम्
देखो तर्हि कवयः अपराह्णे रविमहोदयस्य गृहात् रेलयानेन अन्नं भोक्तुम् अथवा खादितुं स्वस्वगृहं गच्छन्ति अथवा स्वगृहं गच्छन्ति। মানুষেরা, শ্রেয়া ভগিনী ভবতি বদতু, মানুষেরা ঘোরার জন্য মন্দির থেকে সরকারের বাসে সূর্যোদয়ের সময় হাতিবাগান যাচ্ছে। जनाः भ्रमणाय मन्दिरात् সরকারেরটা কি হয়? সর্বকারः सर्वकारस्य বাসযানেন সূর্যোদয় কি सूर्योदय सूर्योदय हस्ति सूर्योदय काले अथवा सूर्योदय समये सूर्योदय काले हाथीबागानটা কি হবে? हाथीबागान इति स्थानस्य नाम। अच्छा, हाथीबागान जनपद गच्छन्ति जनाः नराः मनुष्याः यत्किमपि घोराর জন্য ভ্রমণায় अथवा भ्रमितुं मन्दिरात् सर्वकारयानेन सूर्योदयकाले হাতিবাগান গচ্ছন্তি। ছাত্রটি খাওয়ার ঘর থেকে রোগগুলি নিবারণের জন্য ডাক্তারের গাড়িতে করে শহরের হাসপাতালে যাচ্ছে। हम वदन्तु। छात्रः भोजनालयात् रोगाणां रोगाणां एवं करोतु साकल्येन रोग निवारणाय चिकित्सकस्य यानेन नगरस्य चिकित्सालयं गच्छति। छात्रः भोजनालयात् रोगनिवारणाय चिकित्सकस्य यानेन नगरस्य चिकित्सालयं गच्छति। ज्ञातवत्यः? বলছি যেরকম হচ্ছে মহর্ষি বেদব্যাস আর এই দুটো শব্দ মানে দুটো আলাদা আলাদা শব্দ, এবার আমি একসাথে বলতে পারি মহর্ষি বেদব্যাসঃ, আবার আলাদা আলাদা করে বলতে পারি। মানে কোনটা বেশি ভালো হবে? মহর্ষি বেদব্যাস, এটাই ভালো লাগবে। একসাথে না না, আলাদা করে। মহর্ষি বেদব্যাসঃ অথবা মহর্ষি ব্যাসঃ। আবার তৃতীয় বিভক্তি করলে হবে মহর্ষি না বেদব্যাসেন, এরকম করে। হ্যাঁ, সেটা তো করতে পারো, তখন বাক্যটা একটু চেঞ্জ হবে। হ্যাঁ চেঞ্জ হবে। तर्हि ज्ञातवत्यः भवत्यः? सम्यक्, साधु।
हम्म हम्म कथं श्रोतुम् उक्तवानहं काः श्रुतवत्यः अहम हम भवती श्रुतवती आम कथायाः शीर्षकं किम् कथाया शीर्षक कथाया शीर्षक तो विस्मृतवती विस्मृतवती अस्ति अस्तु परस्मिन् दिवसे वदतु श्रेया भगिनी एकां कथां अहम लिखितवती तर्हि तदेकवारं प्रेषयतु अहं पश्यामि संक्षेपेण अहम लिखितवती अस्तु एकमस्ति ब्राह्मणनकुल कृष्णसर्पकथा दुर्जन संसर्गफलम् अपरमेकम् अंधानां गजदर्शनम् अपरमेकं मुनिमूषिककथा अहं प्रेषयामि अस्तु भवती प्रेषयतु अहं द्रक्ष्यामि अस्तु श्रेया भगिनी एकां कथां लिखित्वा प्रेषयतु आं महोदय एकं कथम् एकं कथा इति स्त्रीलिङ्गे अस्ति अतः एकां कथाम् इति भविष्यति एकां कथां लिखित्वा भवती प्रेषितवती अस्ति अस्तु अहं द्रक्ष्यामि तां कथाम् अहं द्रक्ष्यामि इतोपि कापि चेष्टितवती वा गृहे संस्कृतं वक्तुं पश्यन्तु अहं जानामि भवत्यः बहु सुन्दरं संस्कृतं जानन्ति संस्कृतम् अहं वाक्यं ददामि चेदपि भवत्यः तत्र ट्रान्स्लेशन् कर्तुम् अनुवादं कर्तुं शक्नुवन्ति न वा किन्तु भवत्यः यदि सम्भाषणं न कुर्वन्ति तत्रैव हानिः तत्रैव किम् अस्ति समस्या भवति तत्रैव कदाचित् भवत्यः वक्तुम् इच्छन्ति परन्तु मनसि अस्माकं शब्दः न स्फुरति खलु अहं जानामि अस्य वाक्यम् अहं यदि किञ्चित् कालं प्राप्नोमि तदानीम् अहं वाक्यं कर्तुं शक्नोमि परन्तु किं भवति सम्भाषणे किं भवति सम्भाषणे एकः उभौ पुरतः भवति देविका भगिनी अस्ति सुपर्णा भगिनी अस्ति तर्हि देविका भगिन्याः पुरतः भवति सुपर्णा भगिन्याः पुरतः भवति देविका भगिनी तर्हि एका वदति अपरा उत्तरति पुनः अपरा वदति अन्या एका वदति उत्तरति अन्या शृणोति तत् उत्तरत्वेन सा किमपि वदति अपरा किमपि वदति खलु एवं तु सम्भाषणं भवति न वा भवत्याः सर्वाः प्रायः अत्र याः सन्ति भवत्यः नेट् कृतवती नेट् पास् कृतवत्यः सन्ति भवत्यः तत्र फर्स्ट पेपर मध्ये सिलेबस मध्ये एकं विषयम् आसीत् कम्युनिकेशन्स् आसीत् न वा प्रथमपत्रे एकः विषयः अस्ति कम्युनिकेशन् कथं भवति कम्युनिकेशन् नाम तदेव अस्ति तत्र बहु किमपि अस्ति
ऑडियो विजुअल इत्यादिकमपि अस्ति कम्युनिकेशन मध्ये तेषामपि अन्तर्भावः अस्ति, परन्तु तत्तु अस्ति अस्माकमपि सम्भाषणे तेषाम् अन्तर्भावः अस्ति, परन्तु तथापि अस्माकं प्रयोजनमस्ति। किं प्रयोजनम् अनुसृत्य वयं एनं वर्गं कर्तुम् आगतवन्तः। यथा मम मुखात् किञ्चित् संस्कृतम् आगच्छेत्, अहं किञ्चित् संस्कृतं वक्तुं शक्नुयाम् खलु, तदर्थं वयम् अस्मिन् वर्गे आगतवन्तः। तर्हि अस्माभिरपि ध्यानं देयं तत् अहं संस्कृतेन सम्भाषणं कर्तुं किं किं करोमि, मम एक्टिविटी किं भवति। किञ्चित् किञ्चित् श्रवणं मननं गृहे यदा भवति अथवा परस्परं मित्रैः सह किञ्चित् संस्कृतेन सम्भाषणं, तदानीमेव सम्भाषणम् अधिकं यावदधिकं भविष्यति तावत् सारल्यम् आगमिष्यति। चिन्तयन्तु, आङ्ग्लं वयं नाम प्रथमवर्षात् तदा वयं प्रथमां कक्षां प्रविशामः, ततः आरभ्य पठामः, किन्तु छात्राः वङ्गे बहवः अधिकाः छात्राः आङ्ग्लं वक्तुमेव नैव शक्नुवन्ति, यतोहि वक्तुम् अवकाशः एव न भवति। चिन्तयन्तु, अहं यद् वदामि भवत्यः अवगच्छन्ति न वा? आं महोदय अवगच्छन्ति खलु? आम् आम् महोदय, आम्। स्पष्टम् अवगच्छन्ति, कुत्रापि क्लेशः नास्ति। तर्हि अहं यद् वदामि भवत्यः अवगच्छन्ति, परन्तु भवत्यः यदा वदन्ति तदा किं भवति, तदानीं भवतीनां शिरसि शब्दः न स्फुरति खलु, अयमेव क्लेशः। तर्हि शब्दः यथा स्फुरेत् तदर्थं किं कर्तव्यं, मम शब्दभाण्डारः वर्धनीयः, शब्दस्य भाण्डारः ज्ञानगर्भः वर्धनीयः अस्ति। यस्य उदरं बृहद् भवति स तावद् वक्तुं शक्नोति न वा? उदरं यावत् बृहद् भवति तावद् वक्तुं शक्नोति। तर्हि अस्माकमपि ज्ञानभण्डारः बृहद् भवति चेदेव वयं ततः किञ्चित् किञ्चित् निष्कास्य वक्तुं शक्नुमः। तदर्थं किं कर्तव्यम्, अभ्यासः कर्तव्यः। संस्कृते एकः प्रसिद्धः सुभाषितः श्लोकः अस्ति, अनभ्यास विषं विद्या। अहं पूर्वमपि उक्तवान् खलु, अनभ्यासे विषं विद्या, जीर्णस्य भोजनं विषं, विषं सभा दरिद्रस्य वृद्धस्य तरुणी विषम्। उक्तवान् न वा अहम्? हरि ओम्। अतः अभ्यासः करणीयः, किञ्चित् शब्दभण्डारः अपि अस्माभिर्वर्धनीयः अस्ति। भवत्यः सर्वं जानन्ति, परन्तु वक्तुं किञ्चित् क्लेशः भवति इति अहम् अवगच्छामि। अतः यदि भवत्यः किञ्चित् किञ्चित् प्रत्यहं 10 निमेषं यावत् केनापि भवती चिन्तयति मम तु कोऽपि अथवा कापि मित्रं नास्ति यया सह अहं संस्कृतेन वक्तुं शक्नोमि। अत्रत्येषु वर्गेषु अत्रत्ये वर्गे ये सन्ति तैः सह वार्तां कुर्वन्तु, तैः मित्रैः सह वार्तां कुर्वन्तु, तदैव भविष्यति। भवतीनां परस्परं वार्तालापः भवति वा? उत न भवति, केवलं वर्गे एव भवति। चैटिंग भवति, चैटिंग केनापि सह न भवति, चैटिंग केनापि सह न भवति, कयाचिदपि न भवति। आगच्छति किञ्चित् लिखतु, अरे किं करोति रे, सा वदति अहं पठामि, भवती किं करोति, तदानीम् अन्या वदति अहम् इदानीं भुक्त्वा आगच्छामि, कदा भवत्याः भोजनं कदा भविष्यति, तदा सा वदिष्यति
मम 10 भोजनं भविष्यति। अरे विलम्बः भवति वा? एतावान् विलम्बः कथं? तदनीं सा वदति मम गृहे एवं प्रतिदिनं 10 एव भोजनं भवति। रात्रौ अद्य रात्रौ जागरणं भवति वा? अथवा रात्रौ शयनं भविष्यति? कति वादने शयनं करिष्यति भवती? तर्हि सा वदति अहम् 11 अथवा 11:30 शयनं करिष्यामि। एवं कृत्वा किञ्चित् वर्धयन्तु। चैटिंग अपि भवतु संस्कृतेनैव। कर्तुं शक्यते न वा? शक्यते खलु? देविका भगिनी, भवत्यापि अवकाशः अस्ति। भवत्याः पुत्री अस्ति खलु? आं महोदय। तां किञ्चित् इङ्गितेन दर्शयतु। सा तु संस्कृतं न जानाति खलु? तं वदतु उत्तिष्ठतु। हस्तेन इङ्गितं करोतु, सङ्केतं ददातु। हस्तेन भवती दर्शयतु उत्तिष्ठतु। तदनीं सा अवगच्छति। नाम मम माता निर्दिशति इति उठो, उपविशतु, गच्छतु, तद् दर्शयतु। जलमस्ति तद् भवती अङ्गुल्या दर्शयतु। जलम् आनयतु। आनयति नाम हस्तं किञ्चित् स्वस्मिन् आकर्षयतु, आनयतु। गच्छतु, तत्र इङ्गितेन सङ्केतेन दर्शयतु। तद् वस्तु स्थापयतु। लवणं ददाति, लवणं नयतु, स्थापयतु। सा स्थापयति। एवमेवं इङ्गितेन पुस्तकम् उद्घाटयतु। भवती नाम सङ्केतेन दर्शयति। उद्घाटनं कथं भवति? गमनम्, आगमनं, स्थापनं, शयनं वयं सर्वम् इङ्गितेन कर्तुं शक्नुमः न वा? लेखनं। तदानीं सापि संस्कृतं किञ्चित् वदिष्यति। अन्या भाषा अपि स जानातु, तया भाषया सा संस्कृतमपि जानातु। न वा? संस्कृतम् अस्मासु संस्कृतिं जनयति। न वा? संस्कृतये संस्कृतं। संस्कृतिः नास्ति चेत् समाजः किं भविष्यति? समाजस्य विनाशः भविष्यति खलु? भारतस्य प्रतिष्ठद्वे संस्कृतं संस्कृतस्तथा। यदा यदा हि किं जातं संस्कृतेः विनाशः अभवत्, तदानीं युगस्य विनाशः अभवत्। न वा? आमां। तर्हि अस्माभिः संस्कृतं संस्कृतये, संस्कृतिं जनयितुं किं कर्तव्यं? संस्कृतम् अस्माभिः पठनीयम्। संस्कृतं किं शिक्षयति? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। एषः उपदेशः अतीव महान् उपदेशः अस्ति। अतीव महान् उपदेशः, विशिष्टः उपदेशः अस्ति। तस्य पालनम् अस्माभिः सर्वैः कर्तव्यमस्ति। अतः गृहे किञ्चित् एवमेवं कृत्वा भवती दर्शयतु। तदानीं सापि अवगच्छति। पुनः गीतायाः श्लोकोच्चारणं, किञ्चित् उपनिषदः श्लोकोच्चारणम् इत्यादिकं किञ्चित् कारयतु। संस्कृतं कठिनं नास्ति। अस्माकं वयं किं कठिनतया पश्यामः, अतः कठिनं भाति। संस्कृते यानि शास्त्राणि सन्ति तानि किञ्चित् कठिनानि सन्ति, परन्तु भाषा तु अतीव सरला अस्ति। केवलं व्याकरणस्य वैचित्र्यम् अस्ति। प्रथमं व्याकरणे प्रमादः भवतु नाम तत्तु भवत्येव, सर्वेषां भवति। अतः किं कर्तव्यं? प्रमादः भवति चेदपि तत्र चिन्ता न करणीया। भवती वदति, तदानीं भवती यदा पाठयति
तदानीं तस्याः अपि अभ्यासः भविष्यति। तदानीं भवती यदि कदाचित् इच्छति च अहं कामपि वा संस्कृतं शिक्षयिष्यामि, ज्ञापयिष्यामि, तदानीं सोऽपि साग्रहम् आगमिष्यति न वा? अतः भवत्यः सम्यक् संस्कृतं पठन्तु, संस्कृतं सम्यक् वदन्तु। इतः परं यदि राष्ट्रीय संस्कृत विश्वविद्यालयस्य कदाचित् अवसरः आगमिष्यति चेत् अहं भवतीभ्यः ज्ञापयिष्यामि। स्पोकन संस्कृत टीचर आम् संस्कृत विश्वविद्यालय आम् अनौपचारिक संस्कृत शिक्षकाः भवन्ति खलु, IIT IIM इत्यादिषु संस्कृतं पाठनीयं भवति। यदि भवत्यः सम्यक् सुन्दरं संस्कृतं वदन्ति, भाषा सरला भवति, भाषायां सारल्यं भवति। सारल्यं नाम भाषा किं भवति, तत्र तरङ्गवत् भवेत्, स्थगनं मा भवेत्, भाषायां स्थगनं मा भवेत्। अतः तत् कथम् आगमिष्यति, यदा भवत्यः अभ्यासं करिष्यन्ति तदैव भविष्यति न वा? आं महोदय। अतः भवतीभिः अभ्यासः करणीयः अस्ति। तदासीत् मम भाषणस्य सारः, अभ्यासः करणीयः इति खलु। मम भाषणे महान् कालः गतः अस्ति। इदानीं किञ्चित् पठामः। अहं किञ्चित् वाचालः अस्मि, अधिकं भाषे किञ्चित्। सम्यक् अस्ति महोदय। सम्यक् अस्ति। अधिकं वाग्दनं नोषितम्। अद्य वयम् एकं पाठं वदतु। एतदर्थं भवान् संस्कृतसम्भाषणं चालयति। सम्यक् उक्तवती अस्ति भवती। एतदर्थमेव अहं संस्कृतसम्भाषणं कारयामि। साधु। अस्तु, तर्हि वयमद्य एकं पाठं पठामः। पाठस्य नाम किमस्ति? रथयात्रा। रथयात्रा उत्सवः समाप्तः खलु? आम्। परन्तु वङ्गप्रदेशस्य यानि नाम तथ्यचित्राणि, सीरियल् भवति खलु, सीरियल्। तत्र इदानीमपि चलति रथयात्रा उत्सवः, न चलति न वा? प्रायः चलति इति अहं चिन्तयामि। तथैव अस्माकं पाठ्येपि यद्यपि उत्सवः समाप्तः अस्ति, परन्तु अस्माकं पाठः रथयात्रा विषये एव भविष्यति अद्य। तर्हि पाठस्य शीर्षकं किमस्ति? रथयात्रा। पाठस्य शीर्षकमस्ति रथयात्रा। रथयात्रा, रथस्य यात्रा, रथयात्रा। रथयात्रा लता माला। रथयात्रा रूपाणि कथं भविष्यन्ति? रथयात्रा लता शब्दवद् भवति। रथयात्रा इति यात्रा इति लता, गायिका, शिक्षिका इति वदति अस्ति। रथयात्रा स्त्रीलिङ्गे एव अस्ति। रथयात्रा, रथयात्रे।
रथयात्राः अवगतवती? आम् महोदय। रथयात्रा इति यदि दात्री शब्दवत् भवेत् तर्हि रथयात्रा इत्यत्र तृतीया विभक्तिः भवेत् खलु। पित्रा नाम किम्? अस्ति जनकेन इत्यर्थः। पित्रा नाम जनकेन, मात्रा नाम जनन्या इत्यर्थः अस्ति खलु। रथयात्रा इति स्त्रीलिङ्गे अस्ति। गायिका, माला, शिक्षिका, तथैव रथयात्रा। रूपाणि वदन्तु एकवारं। रथयात्रा, रथयात्रे यात्रा रथयात्रा रथयात्रे रथयात्राः रथयात्रां यात्राया रथयात्राभ्यां रथयात्राः। शोभनम्। रथयात्रे रथयात्रे रथयात्राः खलु। तर्हि पाठ्यबिन्दुः अस्ति अस्माकं सप्तमी विभक्तिः। अस्य पाठस्य पाठ्यबिन्दुः कः अस्ति? सप्तमी विभक्तिः। सप्तमी विभक्तिं स्मरन्ति? नरः, नरे, नरयोः, नरेषु। बालकः किं भविष्यति? बालके, बालकेषु। शिक्षकः, शिक्षके, शिक्षकयोः, शिक्षकेषु। माला, मालायां, मालयोः, मालयोः, मालासु। गायिका, गायिकायां गायिकयोः, अध्यापिका, अध्यापिका, अध्यापिकायाम्, अध्यापिकयोः, अध्यापिकासु। अध्यापिकासु। जननी, जनन्यां, जनन्योः, जननीषु। गृहिणी, गृहिण्यषु। पुनः अंकनी, अंकन्याम्, अंकन्योः, अंकनीषु। लेखनी, लेखन्यां, लेखन्योः, लेखनीषु। लेखनीषु। शोभनम्, उत्तमम्। रवि, रवौ, रव्योः, रविषु। कवि, कवौ, कव्योः, कविषु। कवि, कवौ, कव्योः, कविषु। मुक्ति, मुक्त्यां, मुक्त्योः, मुक्तिषु। मति, मत्यां, मतौ, मतिषु। मत्यां, मतौ, मत्योः, मतिषु। पाठितवान् खलु शुभङ्कर महोदय?
हे शब्दानं पाठवाल? आं महोदय श्रूयते महोदय। साधु शब्द पाठवान्? आं महोदय आं महोदय साधु शब्दस्य पठितवान् किं भविष्यति? साधु साधोः साधुषु साधुषु साधु साधोः साधुषु भानु साध्योः साधुषु भानु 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 भानोः भानुषु भानुषु भानु भान्वोः भानुषु स्मरन्ति खलु? तर्हि किञ्चित् पठामः। किमस्ति? श्री जगन्नाथदेवस्य रथयात्रा विश्वप्रसिद्धा अस्ति। एषा यात्रा प्रतिवर्षम् आषाढमासे पुरुषोत्तमक्षेत्रे प्रचलति। अस्यां यात्रायां भागं ग्रहीतुं भारतवर्षस्य विभिन्नेभ्यः प्रदेशेभ्यः विदेशेभ्यः च अनेके भक्ताः पर्यटकाः च पुरीम् आगच्छन्ति। ते पुरीम् आगत्य त्रिषु रथेषु जगन्नाथं बलभद्रं सुभद्रां च दृष्ट्वा धन्याः भवन्ति। अस्माकं भारतीयपरम्परायाम् एवं प्रसिद्धिः अस्ति यत् रथस्थस्य जगन्नाथस्य दर्शनात् पुनर्जन्म न भवति इति। अस्माकं भारतीयानां जगन्नाथ बलभद्रयोः सुभद्रायां च महती श्रद्धा अस्ति। वयं तेषु अन्येषु देवेषु देवतासु च पूर्णरूपेण विश्वसिमः। तर्हि एकः पठतु। श्रूयते महोदय। पठतु एकः पठतु। कः पठिष्यति? अहं पठामि। पठतु। जगन्नाथदेवस्य रथयात्रा विश्वप्रसिद्धा अस्ति। एषा यात्रा प्रतिवर्षम् आषाढे मासे पुरुषोत्तमक्षेत्रे प्रचलति। अस्यां यात्रायां भागं ग्रहीतुं भारतवर्षस्य विभिन्नेभ्यः प्रदेशेभ्यः विदेशेभ्यः च अनेके भक्ताः पर्यटकाः च पुरीम् आगच्छन्ति। ते पुरीम् आगत्य त्रिषु रथेषु जगन्नाथं बलभद्रं सुभद्रां च दृष्ट्वा धन्याः भवन्ति। अस्माकं भारतीयपरम्परायाम् एवं प्रसिद्धिः अस्ति यत् रथस्थस्य जगन्नाथस्य दर्शनात् पुनर्जन्म न भवति। अस्माकं भारतीयपरम्परायाम् एवं प्रसिद्धिः अस्ति यत् रथस्थस्य जगन्नाथस्य दर्शनात् पुनर्जन्म भवति वा? पुनर्जन्म इति भवति। जन्मन् शब्दः जन्म जन्मनि जन्मानि इति रूपं भवति। अच्छा अच्छा। हरि ओम्। कर्मण शब्देर मतो। नपुंसकलिङ्गे अस्ति। कर्मण शब्देर मतो। आमामाम्। पुनर्जन्म न भवति इति। अस्माकं भारतीयानां जगन्नाथ बलभद्रयोः सुभद्रायां च महती श्रद्धा अस्ति। वयं तेषु अन्येषु देवेषु देवतासु च पूर्णरूपेण विश्वसिमः।
जगन्नाथदेवस्य रथयात्रा विश्वप्रसिद्धा अस्ति। का विश्वप्रसिद्धा अस्ति? जगन्नाथदेवस्य जगन्नाथदेवस्य रथयात्रा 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 विश्वप्रसिद्धा अस्ति। रथयात्राः न, रथयात्रा श्री रथयात्रा जगन्नाथदेवस्य रथयात्रा विश्वप्रसिद्धा अस्ति। एषा यात्रा प्रतिवर्षम् आषाढमासे पुरुषोत्तमक्षेत्रे प्रचलति। कुत्र प्रचलति? प्रतिवर्षम् आषाढे मासे एषा यात्रा पुरुषोत्तम क्षेत्रे पुरुषोत्तमक्षेत्रे प्रचलति। कदा प्रचलति? प्रतिवर्षम् आषाढे मासे प्रतिवर्षम् आषाढे मासे पुरुषोत्तमक्षेत्रे प्रतिवर्षम् आषाढमासे प्रचलति। कुत्र प्रचलति? पुरुषोत्तमक्षेत्रे प्रचलति। अस्यां यात्रायां भागं ग्रहीतुं भारतवर्षस्य विभिन्नेभ्यः प्रदेशेभ्यः च विदेशेभ्यः च अनेके भक्ताः पर्यटकाः च पुरीम् आगच्छन्ति। कुत्र आगच्छन्ति? पुरीम् आगच्छन्ति। पुरीम् आगच्छन्ति। पुरीं के आगच्छन्ति? अनेके भक्ताः भारतवर्षस्य विभिन्नेभ्यः प्रदेशेभ्यः विदेशेभ्यः च अनेके भक्ताः पर्यटकाः च पुरीम् आगच्छन्ति। अनेके भक्ताः पर्यटकाः च पुरीम् आगच्छन्ति। अनेके भक्ताः पर्यटकाः कुतः आगच्छन्ति? भारतवर्षस्य विभिन्नेभ्यः प्रदेशेभ्यः विदेशेभ्यः च अनेके भक्ताः पर्यटकाः च पुरीम् आगच्छन्ति। ते किमर्थं पुरीम् आगच्छन्ति? रथयात्रां द्रष्टुं ते पुरीम् आगच्छन्ति। अस्यां यात्रायाम् भागं ग्रहीतुम् अस्यां यात्रायां भागं ग्रहीतुम् आगच्छन्ति। अनन्तरं किं वदन्ति? ते पुरीम् आगत्य त्रिषु रथेषु जगन्नाथं बलभद्रं सुभद्रां च दृष्ट्वा धन्याः भवन्ति। कथं धन्याः भवन्ति? पर्यटकाः धन्याः भवन्ति। कथं धन्याः भवन्ति? कि कारणे धन्य হয় ওনারা? त्रिषु रथेषु जगन्नाथं बलभद्रं सुभद्रां च त्रिषु रथेषु जगन्नाथं बलभद्रं सुभद्रां च दृष्ट्वा धन्याः भवन्ति। अस्माकं भारतीय परम्परायाम् एवं प्रसिद्धिः अस्ति यत् रथस्थस्य जगन्नाथस्य दर्शनात् पुनर्जन्म न भवति। भारतीय परंपरायां प्रसिद्धिः का अस्ति? रथस्थस्य जगन्नाथस्य दर्शनात् पुनर्जन्म न भवति। रथस्थस्य जगन्नाथस्य दर्शनात् पुनर्जन्म न भवति। अस्माकं भारतीयानां जगन्नाथ बलभद्रयोः सुभद्रायां च श्रद्धा अस्ति। भारतीयानां श्रद्धा कुत्र अस्ति? भारतीयानां जगन्नाथ बलभद्रयोः सुभद्रायां च बलभद्रयोः सुभद्रां च अत्र जगन्नाथ बलभद्रयोः जगन्नाथ बलभद्रयोः सुभद्रायां च
विभक्त्यः द्विवचनमस्ति वा? सुभद्रायां च महती श्रद्धा अस्ति, द्विवचनं नास्ति, सप्तमी अस्ति। जगन्नाथ बलभद्रयोः इति एक साकल्येन भविष्यति, यत्र पृथक् जातमस्ति। जगन्नाथ बल विभक्ति द्विवचनम्। सुभद्रायाम् इति प्रथमा विभक्ति, सप्तमी विभक्ति एकवचनम्। अहं यत् पाठं पाठितवान् अस्मि, ततः सर्वेभ्यः पाठेभ्यः परीक्षायां प्रश्नाः आगमिष्यन्ति। परीक्षा भविष्यति खलु? आं भविष्यति। अतः पाठान् किञ्चित् मनोयोगेन पठन्तु। कुत्रचित् क्लेशः अस्ति चेत्, नास्ति चेत् पुनः अहं कथाया पाठस्य सारमपि लेखितुं वक्तुम् अर्हामि। অবগচ্ছন্তি? আমি বলে দিতে পারি এই পাঠটির সার বস্তু কিছু লেখো নিজের ভাষাতে। কিম কর্তুমর্হন্তি খলু ভবন্তঃ ভবত্যः? আমি কিছু তোমাদের এই গল্পে যেই পাঠগুলো পড়িয়েছি সব তো আমি গ্রুপে দিয়ে দিয়েছি। তো এই সমস্ত পাঠগুলো আমি তোমাদেরকে পরীক্ষায় দিতে পারি, যে এক একটি পাঠের কিছু সার তোমরা লেখো, বা এখান থেকে শর্ট প্রশ্ন দিতে পারি কিছু কিছু পাঠ থেকে, ঠিক আছে? বা কিছু কিছু পাঠের আমি কিছু কিছু পদ দিয়ে দেব, ঠিক আছে? সেই পদে কি বিভক্তি আছে, কোন বচন আছে, সেগুলো নির্ণয় করতে হতে পারে। এই যে সারমর্মগুলো আমরা যদি লিখে আপনাকে পাঠাই, মানে সেগুলো ঠিক হচ্ছে কিনা সারমর্মটা দেখে যদি একটু বলে। আচ্ছা, ওটা আমি দেখে দেবো। আর একটা যেটা পরীক্ষায় এরূপও আমি দিতে পারি, দুটো চিত্র আমি দিয়ে দেব, ওই চিত্রটা দেখে তোমাদেরকে বলতে হবে, তোমাদের একটা সম্ভাষণ ওখানে কল্পনা করতে হবে, দিয়ে ওটা তোমাদেরকে লিখতে হবে। বুঝতে পারছো? ধরো একটা মহিলা একটা দোকানে গেছে, শাড়ির দোকানে শাড়ি কিনতে গেছে, তাদের দুজনের মধ্যে কি ধরনের কথাবার্তা হতে পারে? বুঝতে পারছো আমি কি বলতে চাইছি? তো বা একটা ছেলে একটা ক্লাসে ঢুকছে, স্যার তাকে বাধা দিচ্ছে, ঠিক আছে? ধরো সে টাইমের পরে এসছে, তখন স্যার তাকে তার সেই ছেলেটার সঙ্গে তার কিছু কথোপকথন এরূপ করে শুনতে পাচ্ছ? इदानीं पठामः। पुरुषोत्तमक्षेत्रस्य समीपे गुण्डिचा मन्दिरमस्ति। देवी गुण्डिचा अत्र अस्मिन् पाठे कुत्रापि नाम अत्र पुनः अवशिष्टः अस्ति खलु? वयं तेषु अन्येषु देवेषु देवतासु च पूर्णरूपेण विश्वसिमः। अर्थात विश्वसिमः नाम वयं विश्वासं कुर्मः इत्यर्थः। विश्वसिमः नाम विश्वासं कुर्मः, वयं विश्वासं कुर्मः। वयं केषु केषु विश्वसिमः? अन्येषु देवेषु देवतासु पूर्णरूपेण विश्वसिमः। वयं तेषु नाम जगन्नाथे बलभद्रे सुभद्रायां च इतोपि अन्येषु देवेषु देवतासु च सर्वेषु पूर्णरूपेण विश्वसिमः।
হ্যালো মহোদয় বিশ্বসীমः বিশ্বসীম অর্থ কি ভবিষ্যতে? विश्वसीमः হুম? विश्वसी कीदृशं रूप अत्र अत्र धातु अस्ति श्वसीति इति रूपं भवति बि इति उपसर्गः अस्ति धातोः नाम किं? श्वस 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 श्वसीति হ্যাঁ মানে এই যে বায়ু প্রাণবায়ু নেই না শ্বসনম প্রশ্বসনম শ্বসিতি প্রশ্বসিতি শ্বাসিতি মানে শ্বাস নিচ্ছে প্রশ্বসিতি মানে হচ্ছে শ্বাস ছাড়ছে कस्मिन् लकारे भवति? लट् लकारे अस्य रूपस्य लट् लकारे भवति? হ্যাঁ লট লকারে উত্তম পুরুষ বহুবচনে বিশ্বসীমः इति रूपम् रूपं कीदृशं भवति? বিশ্বাস হ্যাঁ করছি আমরা বিশ্বাস করছি আমরা এরকম হ্যাঁ আমরা বিশ্বাস করি আর আমরা জগন্নাথ দেবের জগন্নাথ বলরাম সুভদ্রার সঙ্গে অন্য দেবদত্তেরও পূর্ণরূপে বিশ্বাস করি আমরা বয়ম তেষু অর্থাৎ জগন্নাথে বলভদ্রে সুভদ্রাতে তাছাড়াও ওদের সঙ্গে অন্যান্য যে আমাদের দেব এবং দেবীরা আছে তাদেরকেও আমরা কি করি পূর্ণরূপে বিশ্বাস করি এই অর্থ সপ্তম বিভক্তি গঠন ভবিষ্যতে মহোদয় অত্র হ্যাঁ শব্দ বিশেষ নিয়মः अस्ति वा? शब्द किं अहं नावगच्छामि किं वदति वदतु अत्र विशेष नियमः अस्ति वा? सप्तम वदतु अन्येषु देवेषु देवतासु इत्यत्र सप्तम विभक्ति अस्ति तत्र कोऽपि विशेष नियमः अस्ति वा? দ্বিতীয় বিভক্তিরও তো প্রয়োগ করতে পারি ও अन्याम देवताम अन्य देवताते देवताকে আশ্রয় করে আর কি আধার এই বিশ্বাসের আধার দেবতা বিশ্বাসের আধার হচ্ছে দেবতা বুঝতে পেরেছো তাই এখানে করা হয়েছে আমরা যদি এখানে দ্বিতীয় বিভক্তি করি তাহলে কোনো ভুল হবে? वयं तान् अन्यान् देवान् देवताश्च पूर्णरूपेण विश्वसीमः এটাও করতে পারো তুমি বুঝতে পেরেছো ওটাও করা যায় কিন্তু এখানে দেবতাকে আশ্রয় করে আধার এই অর্থে দেবতা আধার আমার বিশ্বাসের আধার হচ্ছে দেবতা তাই ওখানে সপ্তমী করেছে বুঝতে পেরেছো বিশেষ নিয়ম তো আমার জানা নেই প্রমাণে বিশ্বসীমः এরকম হয় কি? প্রত্যক্ষ প্রমাণে বিশ্বসীমः अस्य प्रमाणे विश्वसीमः वयं प्रत्यक्ष प्रमाणे विश्वसीमः हाँ प्रत्यक्ष प्रमाणे विश्वसीमः प्रयोगः भवति আমরা প্রত্যক্ষ প্রমাণে বিশ্বাস করি अनन्तरं किम् अस्ति अत्र सन्ध्या अस्ति वा इतोपि कोऽपि सन्ध्या अस्ति सन्देहः नास्ति सन्ध्या नास्ति तर्हि एकवारं महोदय श्वसी इति धातोः नाम श्वसी इति धातोः नाम श्वसी नाम श्वास इति अवशिष्यते किम् अवशिष्यते श्वास यथा क्री धातु इति वयं वदामः परन्तु पाठे अस्ति डु क्रीं करणे गम इति धातुर् वदामः किन्तु धातु स्वरूपम् अस्ति गमली गतौ स्था धातु वदामः परन्तु धातु किमस्ति स्था गति निवृत्तौ
इति धातुरस्ति। तथैव धातुरस्ति श्वसि, किन्तु तत्र श्वास इति अवशिष्यते, अतः धातुः श्वास इति वयं सामान्येन वदामः। अतः स्वसीति स्वसितः एवं भवति। श्वसीति श्वसितः एवं रूपाणि। अस्तु अस्तु अस्तु। पश्यन्तु, अहं दर्शयामि। श्वास प्राणने पश्यन्तु, श्वसिति श्वसितः श्वसन्ति, श्वसिषि श्वसितः श्वसिथ, श्वसिमि श्वसिवः श्वसिमः। अत्र बि योज्यते चेत् विश्वसिति विश्वसितः विश्वसन्ति, विश्वसिषि विश्वसितः विश्वसिथ, विश्वसिमि विश्वसिवः विश्वसिमः। अधातु यथा अस्ति अत्ति अत्तः अदन्ति अत्सि अत्थः अत्थ अद्मि अद्वः अद्मः, तथैव विश्वसिति विश्वसितः विश्वसन्ति एवं रूपाणि भवन्ति। अस्तु अवगतवती? अस्तु, अवगच्छामि। श्वास प्राणने इति धातुः अस्ति। उपसर्गयोगे धातोः अर्थः परिवर्तते किञ्चित्। उपसर्गप्रभावात्। तर्हि आम् वदन्तु, पठन्तु कश्चित्। जयश्री भगिनी पङ्क्तिं भवती पठतु। पुरुषोत्तमक्षेत्रस्य पुरुषोत्तमक्षेत्रस्य समीपे गुण्डीचामन्दिरम् अस्ति। देवी गुण्डीचा जगन्नाथस्य मातृश्वसा भवति। मातृश्वसा भवति, मातृश्वसा भवति, मातृश्वसा भवति। त्रयाणां देवानां रथः त्रयाणां देवानां रथः सिंहदारात् आरभ्य गुण्डीचामन्दिरं यावत् गच्छन्ति। देव्याः सुभद्रायाः रथः अग्रजयोः रथयोः मध्ये चलति। 9 दिनानि यावत् एते त्रयः गुण्डीचामन्दिरे तिष्ठन्ति। तत्र गत्वा भक्ताः देवानां दर्शनं कुर्वन्ति। भजनं कीर्तनं च कुर्वन्ति। रथयात्रायाः पुर्याः गजपतिराजः त्रिषु रथेषु गत्वा सुवर्ण सम्मार्जन्य रथान् परिष्करोति। सुवर्ण सम्मार्जन्य रथान् परिष्करोति। अनन्तरं तेषु सुगन्धजलं सिञ्चति। भक्ताः जयतु जगन्नाथः इति उक्त्वा रथस्य रज्जुं कर्षन्ति। अस्तु अस्तु, अंकिता भगिनी
अंकिता भगिनी श्रूयते? आं महोदय। अत्र अत्रत्यां पङ्क्तिं पठतु। न केवलस्य जगन्नाथस्य न केवलं जगन्नाथस्य अपि तु भारतवर्षे अन्येषां देवानाम् अपि रथयात्रा भवन्ति, परन्तु तासु सर्वासु रथयात्रासु जगन्नाथस्य रथयात्रा विशिष्टा। एषः रथयात्रोत्सवः विश्वस्य जनान् पुरीं प्रति आकर्षति। पुरुषोत्तमक्षेत्रे वर्तमानः समुद्रः अत्र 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 एकः छेदः वर्तते। अत्र पुरुषोत्तमक्षेत्रे वर्तमानः समुद्रः अपि पुरुषोत्तमक्षेत्रे वर्तमानः समुद्रः अपि पर्यटकानाम् आकर्षणबिन्दुः भवति। वर्तमानः समुद्रः अपि पर्यटकानाम् आकर्षणबिन्दुः भवति। पुरुषोत्तमक्षेत्रस्य समीपे गुण्डिचमन्दिरमस्ति। किं मन्दिरमस्ति? गुण्डिचामन्दिरमस्ति। कुत्र अस्ति गुण्डिचमन्दिरं? पुरुषोत्तमक्षेत्रे पुरुषोत्तमक्षेत्रस्य समीपे पुरुषोत्तमक्षेत्रस्य समीपे गुण्डिचमन्दिरम् अस्ति। देवी गुण्डिचा जगन्नाथस्य मातृश्वसा भवति। देवी गुण्डिचा जगन्नाथस्य का भवति? गुण्डिचा जगन्नाथस्य मातृश्वसा भवति। मातृश्वसा भवति। मातृश्वसा नाम मासी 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 मायेर बोन मासी। देवी गुण्डिचा जगन्नाथस्य मातृश्वसा भवति। त्रयाणां देवानां रथाः सिंहद्वारादारभ्य गुण्डिचा मन्दिरं यावत् गच्छन्ति। किं यावत् गच्छन्ति? आरभ्य गुण्डिचा मन्दिरं गुण्डिचा मन्दिरं यावत् गच्छन्ति। त्रयाणां देवानां रथाः सिंहद्वार कुतः आरभ्य गुण्डिचा मन्दिरं यावत् गच्छन्ति? सिंहद्वारात् आरभ्य सिंहद्वारात् आरभ्य गुण्डिचा मन्दिरं यावत् गच्छन्ति। सिंहद्वारादारभ्य गुण्डिचा मन्दिरं यावत् गच्छन्ति। केषां रथाः गच्छन्ति? त्रयाणां देवानां सिंहद्वारात् आरभ्य गुण्डिचा मन्दिरं यावत् गच्छन्ति। त्रयाणां देवानां रथाः। नवदेव्याः सुभद्रायाः रथः अग्रजयोः रथयोः मध्ये चलति। अग्रजयोः रथयोः मध्ये कस्याः रथः चलति? देव्या सुभद्रायाः रथः सुभद्रायाः अग्रजौ कौ? जगन्नाथः
जगन्नाथः बलभद्रश्च। कृष्ण बलभद्रौ कृष्ण बलभद्र तो जगन्नाथ बलभद्रौ बलभद्रौ सुभद्रयाः सुभद्रायाः अग्रजौ स्तः। नवदिनानि यावत् एते त्रयः गुण्डिचा मन्दिरे तिष्ठन्ति। कुत्र तिष्ठन्ति? गुण्डिचा गुण्डिचा मन्दिरे मन्दिरे तिष्ठन्ति। मन्दिरे तिष्ठन्ति। के तिष्ठन्ति? त्रयः गुण्डिचा मन्दिरे जगन्त्रयः तिष्ठन्ति। त्रयः तिष्ठन्ति। कति दिनानि तिष्ठन्ति? नवदिनानि यावत् तिष्ठन्ति। 9 दिनानि यावत् नवदिनानि यावत् तिष्ठन्ति खलु। तत्र गत्वा भक्ताः देवानां दर्शनं कुर्वन्ति। कस्य दर्शनं कुर्वन्ति? देवानां दर्शनं देवानां दर्शनं ये कुर्वन्ति। देवानां दर्शनं कुर्वन्ति? भक्ताः देवानां दर्शनं देवानां दर्शनं कुर्वन्ति। कुत्र गत्वा ते भक्ताः देवानां दर्शनं कुर्वन्ति? गुण्डिचा मन्दिरे गत्वा मन्दिरं गत्वा भक्ताः मन्दिरे देवानां दर्शनं कुर्वन्ति। भजनं कीर्तनं च कुर्वन्ति। तत्र गत्वा भक्ताः देवानां दर्शनं कुर्वन्ति। केषां दर्शनं कुर्वन्ति? देवानां दर्शनं कुर्वन्ति। के कुर्वन्ति? भक्ताः कुर्वन्ति। भक्ताः देवानां दर्शनं कुर्वन्ति। भजनं कीर्तनं च कुर्वन्ति। किं कुर्वन्ति? भजनं कीर्तनं कुर्वन्ति। कुर्वन्ति। रथयात्रायाः पूर्वं पुर्याः गजपतिराजः 3 रथेषु गत्वा सुवर्णसम्मार्जन्य रथान् परिष्करोति। कान् परिष्करोति? रथान् परिष्करोति। कया रथान् परिष्करोति? गणपति राजेन गजपतिराजः कया रथान् परिष्करोति? सुवर्ण समर्यन रथान् सुवर्ण सम्मार्जन्य रथान् सुवर्ण सम्मार्जन्य रथान् परिष्करोति। कः परिष्करोति? गजपति राजा गजपतिराजः गजपति सुवर्ण सम्मार्जन्य रथान् परिष्करोति। गजपति राजा नाम একটা হাতি আর কি। সে গিয়ে সুবর্ণ সম্মার্জনী নাম কি? ঝাঁটা महोदय ওনার কিছু ঝাঁটা। गजपतिराजः तो হ্যাঁ महोदय गजपतिराजा तो এখানকার যে রাজা তাকে গজপতি রাজা বলে। হ্যাঁ হ্যাঁ আচ্ছা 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 হ্যাঁ ওই বংশের কিছু একটা আচ্ছা ওই রাজা ঝাড় দেয় আগে রথের আগে। अत्र पूर्वपुर्या तत्र किं पूर्वं रथयात्रायाः पूर्वं পূর্বম पुर्याः পুরিয়াহ থেকে পুরীর থেকে তো পুরীর গজপতি রাজা। अतः পুরিয়াহ গজপতিরাজ না পুরীর গজপতিরাজ। ও আচ্ছা আচ্ছা যিনি মন্দিরের প্রধান যিনি হয় উনি হবে হয়তো। না ওখানকার যে রাজা আছেন না মানে পারিবারিক রাজা ওই হ্যাঁ ওই মানে যারা মেন পুরীর একজন রাজা আছেন সেই রাজা যিনি মন্দির প্রতিষ্ঠা করেছিলেন ওই রাজা কি? আচ্ছা জানি না, মানে রাজা রাজবংশের আর কি গজপতি রাজা আছেন উনি ঝাঁট দেন আগে তারপরে রথ চলে। अत्र 3 रथेषु गत्वा ওই গজপতি
त्रिषु रथेषु माने तीनटी रथे গিয়ে सुवर्ण सम्मार्जन्या रथान परिष्करोति। सुवर्ण তাহলে সোনার বলছে ওই নির্মিত সম্মার্জনিত। ওই হ্যাঁ গতবার যোগে হচ্ছে আধারে কর্ম হয় না, তো এখানে কি হয় না? আচ্ছা, ও ত্রিশু রথেষু গত্বা, হ্যাঁ এই প্রয়োগটা ভুল আছে মনে হচ্ছে আমার। প্রয়োগটা ভুল আছে, ঠিক ধরেছো। একটা বইতে আমার থেকে আমার নেওয়া, সম্ভবত বইটাতে এটা ভুল আছে। তাহলে ত্রিশু রথেষু গত্বা হবে না, কি হবে তাহলে? প্রয়োগটা কি হবে? कः प्रयोगः भविष्यति? अत्र द्वितीया विभक्ति भविष्यति। त्रिषु रथेषु गत्वा, এখানে আমি ওখানে দেখছি প্রয়োগটা আছে, কিন্তু এটা হবে না। এটা ত্রিন রথান গত্বা হবে মনে হচ্ছে। त्रीन् रथान् गत्वा, हाँ, त्रीन् रथान् गत्वा। त्रिषु रथेषु इति प्रयोगः भवति न वा अहम् एकवारं ज्ञात्वा वदिष्यामि। वस्तुतस्तु प्रायः न भवेत् इति अहं चिन्तयामि। अयं प्रयोगः सम्भवति न वा इति एकवारम् अहं पश्यामि। एकं विद्यालयं गत्वा विद्यालये छात्रः तत्र तु भवति, विद्यालये गत्वा इत्यादिकं तु न भवति। यदि यतः मया स्वीकृतमस्ति तत् पुस्तकमपि बहु सम्यक् अस्ति। तत्र कथम् एवम् अस्ति, एकवारं द्रष्टव्यम्। आम्, दृष्ट्वा अहं वदिष्यामि। अनन्तरं तेषु सुगन्धजलं सिञ्चति। कुत्र सिञ्चति? त्रिषु रथेषु सुगन्धजलं सिञ्चति। सुगन्धजलं सिञ्चति। त्रिषु रथेषु सुगन्धजलं सिञ्चति। भक्ताः जयतु जगन्नाथः इति उक्त्वा रथस्य रज्जुं कर्षन्ति। किं कुर्वन्ति? जयतु जगन्नाथः इति उक्त्वा रथस्य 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 रज्जुं रज्जुं कर्षन्ति। जयतु जगन्नाथः इति जयतु जगन्नाथः इति उक्त्वा रथस्य रज्जुं कर्षन्ति। स्पष्टमस्ति? सन्देहः नास्ति खलु? हरि ओम्। सन्देहः न। न केवलं जगन्नाथस्य अपि तु भारतवर्षे अन्येषां देवानामपि रथयात्राः भवन्ति। न केवलं जगन्नाथस्य अपि तु भारतवर्षे अन्येषां देवानामपि रथयात्राः भवन्ति। साउथ इंडियन मध्ये अर्थात दाक्षिणात्य प्रदेशे तत्र नाम यदा कदापि यदि नाम किमपि महत् अनुष्ठानं भवति तत्र देवस्य रथयात्रा भवति। तिरुपतौ तिरुपति बालाजी मन्दिर वेंकटेश्वर मन्दिरम् अस्ति, जानन्ति? जानामि। वेंकटेश्वर मन्दिरम् गतवती अस्ति वा भवतीषु कापि? अहं जानामि। एकवारं गतवान्, अहं द्विवारं तत्र गतवान्। तत्र नाम एकवारं सोपानानि सन्ति, बहूनि सोपानानि सन्ति। प्रायः प्राय 4000 4,500 प्राय चतुस्सहस्रं तथा नास्ति, 3600 एवं किमपि अस्ति। 3600 सीढ़ी। एवं सोपानानि उत्तीर्य अहं तत्र गतवान्। बहु सम्यक् अस्ति मन्दिरं, बहु बहु किमपि नाम इदानीं तु इतोपि समयः तत्र स्वीकुर्वन्ति ते। होरा नाम
एकं दिवसे तत्र उचित दर्शनं देवस्य विग्रहः अस्ति, सः अतीव महान् विग्रहः अस्ति, देवः अस्ति। अतः तत्रापि देवस्य यदा अभिषेकः भवति तदानीं देवस्य रथयात्रा भवति। केवलं जगन्नाथस्यैव रथयात्रा भवति इत्यपि न, भारतस्य अन्यासु दिक्षु अपि देवानां रथयात्रा भवति। अस्माकं वङ्गे तु तथा न भवति, परन्तु दाक्षिणात्यप्रदेशेषु बहुत्र भवति। बहुत्र देवानां यथा पद्मावती मन्दिरमस्ति, पद्मत्यां भवति, वेङ्कटेश्वरस्य भवति, नारायणस्य भवति। यथा महाराष्ट्रे गणेश पूजा, गणेश चतुर्थी भवति खलु, गणेशस्य रथयात्रा भवति न वा? तत्र भवति। अतः किम् उच्यते, भारतवर्षे न केवलं जगन्नाथस्य अपि तु भारतवर्षे अन्येषां देवानामपि रथयात्राः भवन्ति, परन्तु तासु सर्वासु रथयात्रासु जगन्नाथस्य रथयात्रा विशिष्टा। विशिष्टा कस्याः रथयात्रा, कस्य रथयात्रा विशिष्टा? जगन्नाथस्य रथयात्रा एषः रथयात्रोत्सवः विश्वस्य जनान् पुरीं प्रति आकर्षति। किम् आकर्षति? एषः रथयात्रा, एषः रथयात्रोत्सवः आकर्षति। कान् आकर्षति? विश्वस्य जनान् कुत्र आकर्षति? पुरीं प्रति आकर्षति। पुरीं प्रति आकर्षति। अर्थः स्पष्टः अस्ति। प्रतिवर्षं बहवः जनाः तत्र आगच्छन्ति देवस्य दर्शनाय। पुरुषोत्तमक्षेत्रे वर्तमानः समुद्रः अपि पर्यटकानाम् आकर्षणबिन्दुः भवति। पुरुषोत्तमक्षेत्रे इतोपि विशिष्टं किमस्ति? विशिष्टः समुद्रः वर्तते। पर्यटकानाम् पुरी आकर्षणबिन्दुः भवति खलु, पुरी बीच् आमां भवति। गच्छन्ति पुरी प्रदेशात्, ओडिशातः गच्छन्ति खलु। झञ्झाः आगच्छन्ति, सर्वं कुतः गच्छन्ति? यदा आगच्छन्ति असंख्यां प्रभावः पुर्यामेव भवति अधिकतया, न वा? तर्हि अवगतवत्यः भवत्यः? आं महोदय। हरि ओम्। सर्वं स्पष्टमस्ति, क्लेशः नास्ति? नास्ति क्लेशः। अस्तु, तर्हि अत्रैव विरमामि। सर्वेभ्यः शुभरात्रिः, धन्यवादः। महोदय। हाँ।